यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अधर्मस्य तदात्मानम् सृजाम्यहम् परित्राणाय साधूना विनाशायच दुष्कृता धर्म संस्था संभवा जय श्री कृष्ण प्रार्थना वसुदे देवं कंशचाडूरमर्दनम् देवकी परमानन्दं कृष्णो वन्दे जगद्गुरुं श्रीकृष्णो वन्दे जगद्गुरुम् ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ पञ्चमोऽध्यायः अर्जुन उवाच संन्यासङ्कर्मणां कृष्ण पुनर्योगं च संशसि यत् श्रेय एतयोरे कन्मे प्रोहि सुनिश्चितम् श्रीभगवानुवाच सन्न्यासकर्मयोगश्च निःश्रेयसकराभु तयोस्तु कर्मसंन्यासात् कर्मयोगो विशिष्यते ज्ये यश्च नित्यसन्न्यासीयो नद्वेष्टिनकाङ्क्षति निदन्तो हि महाबाहो सुखम्बन्धात् प्रमृज्यते साङ्ख्ययोगोऽ पृथग् प्रवदन्ति न पण्डिताः एकमप्यस्ति तर् सम्यग् उभयोर्विन्दति फलम् यत्साङ्ख्यैः प्राप्यते स्थानम् तद्योगैरपि गम्यते एकं साङ्ख्यं च योगम् च य पश्यति न पश्यति सन्न्यासस्तु महाबाहो योगयुक्तो मुनिर्ब्रह्मनचिरे गादिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि नैव किञ्चित् करोमीति युक्तो मन्ये तत् वि पश्चन् सृन्वन्स्पशन् जिग्रन्नस्मन् गच्छन् सुपञ्चसन् कल्पन्विशन् गृह्णन् मिशन्निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् न्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवां कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि एर योगिनः कर्म कुर्वन्ति सङ्गं युक्त कर्म फल त्यक्वा शांति मनोति नैष्ठी अयुक्त काम कारेण फले शक्त निबध्य सर्वकर्मा मनसा सन्यास्ते सुख वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तितं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं गम सवा वस्तु प्रवर्तते नादत्ते कशचित् पाप न चैव सुकितं विलोह अज्यानेन वितन्ज्ञानं ते न मेहन्ति जन्तवः ज्ञानेन तु तर्ज्ञानै येषा नाशितमात्मनः एषा वामादित्यज्ञानम् प्रकाशयति तत्परम् तद्बुद्धयस्तदात्मानस्तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषः विद्यानय ब्रह्मणे ग्रीचैब शुपाक च पदीता शमदर्शिन हेब ततर्जित सर्गो यशा शामे स्थित मन सम ब्रह्म तस्मा ब्रह्मणि स्थिता

ये ही संस्पर्शजा भोगा दुख यो नय एवते आद्यंतवंत कौंते अनते सुरमते बुध शक्नोति हाय वयशोडुं प्राक् शरीर कामसोदोद्भो वेगं शयिस्तर्षसुखी नरः योऽन्तसुखोऽन्तरारामस्वभान्तर्ज्योतिरेवयः ता स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोदिकर्षति लभन्ते ब्रह्मनिर्वाणम् ऋषयस्फीडकल्मषः भिन्नद्वैदायतात्मानः सर्वभूतहि तीरताः कामत्रोदवियुक्ता ना ्रह्मनिर्वाणौ वर्तते विदितात्मनाम् वर्षान् कृत्वा बहिर्बाह्यांश्चुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ पीत्वा नाशाभ्यन्तर्चारिणौ

ॐ तश्च दिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायै योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु योगेशं सचिदानन्दो वासुदेवं व्रजप्रियं धर्मसौहापकौ वीरं कृष्णौ वन्दे जगद्गुरुं श्रीकृष्णौ वन्दे जगद्गुरुं जय श्रीकृष्ण श्रीगुरुचरण सरोजर ज मुकुरु सुधारी वरणौ रघुवर विमलजसु जोदाय तनु बुद्धिहीनतनुजानिके सुमिरौ पवन कुमार बलबुधि विद्यादेहुमुहि हरं कले विकार। जय हनुमान सागर जय कपि सती मुलोकौजागर रामदूत अतुलित बलधामा अंजनी पुत्र पवन सुतनामा महावीर विक्रम बजरन् निवार सुमति के सङ्गी कञ्चन परन विराज सुबेसा कानन कुण्डल कुञ्चित केसा हाथ वज्र औ ध्वजा विराजे कान्धे मूज जने साजे शङ्कर सुवन केसरी नन्दन तेज प्रताप महाजगवन्दन विद्यावान कुनीयति चातुर राम काज करिवे को आतुर प्रभु चरित्र सुनिवे कोरसिया राम लखन सीतामन बसि सूक्ष्म रूप धरि सी दिखावा विकट रूप धरि लंक जरावा भीम रूप धरि असुर संहारे राम चंद्र के काज सवारे लाय सजीवन लखन आए, श्री रघुबीर हर शिवर लाए रघुपति की नी बहुत बड़ाई तुम मम प्रिय भरत सम भाई सहस बदन तुम रोजस गावे अस कही श्रीपति कंठ लगावे सनकादिक ब्रह्मा नारद सारद सहित अहिसा जम कुबेर दिख जहाँ ते कवि को विद कै तुम उपकार सुप्री बहिकी की राम मिलाय राज पद दीना तुम्हारो मंत्र विभीषण माना लंकेश्वर है सब जग जाना जुग सहस्र जो जन पर भानुली मुत्रिका मेली मुखमाही जलधिरांग गए अचरज नाही दुर्गम काज जगत के जेते सुगम अनुग्रह तुम्हारे देते ते। राम दुआरे तुम रखबारे बोतना आज्ञा बिनु पैसारे सब सुख लह तुम्हारी सरना तुम रक्षक काहू को डरना आपन तेज संभारो आपे तीनों लो कापे भूत पिशाच निकट नहीं आवे महावीर जब नाम सुनावे नासे रोग हरे सब पीरा जपत निरन्तर हनुमत वीरा ते हनुमान मन क्रम वचन ध्यान जो लावे सब पर राम तपस्वी राजा दिन के काज सकल तुम साजा और मनोरथ जो कोई लावे अमित जीवन फल पावे चारों जुग पर ताप तुम्हारा है पर सिद्ध जगत उजियारा साधु संत के तुम रखवारे असुर निकंदन राम दुलारे अष्ट सिद्धि नौ निधि के दाता असवर दीन जा... जानकी माता राम रसायन तुम्हारे पासा सदा रहो रघुपति के दासा तुम्हारे भजन राम को पावे जनम जनम के दुख बिसरावे अंतकाल काल पर पुर जाए भक्त कहाई। और देवता चित्तन धरई हनुमत से सर्व सुख करई संकट कटे मिटे सब पीरा जो सुमिरे हनुमत बल वीरा जय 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 हनुमान गुसाई कृपादेव किनाय जो बार पाठ कर कोई ही झूट महा सुख हो पढे हनुमान साखी सा, गौरी सा, तुलसीदास सदा हरि जय महडेरा पवन तनय संकट मंगल रूप, राम लखन सीता सहित हृदय सुर भूप सियावर रामचंद्र की जय पवन सुत हनुमान की जय उमा